श्री वक्रतुंड महाकाय सूर्यकोटि सम प्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ओम गण गणपतये नमः। ओम श्री विघ्नेश्वराय नमः। ओम हेमवर्णाय हृदये नमः। ओम सर्वज्ञानभूषिताय नमः। ओम पूर्णाय पूर्णमदाय शुभाय नमः। ओम सौभाग्यप्रदाय धनधान्ययुक्ताय लाभाय नमः। ओम श्रीं गं सौभाग्यगणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ओम गणेशरणं छिन्धि वरण्यं हुं नमः फट। ओम गम गणपतये मम गृहे धन धान्य समृद्धिं पुरय पुरय नमः। ओम ग्लाम ग्लीं ग्लूं गम गणपतये नमः। सिद्धिं मे देहि बुद्धिं प्रकाशय ग्लूं ग्लीं ग्लां फट स्वाहा। ओम नमो सिद्धि विनायकाय सर्वकारकर्त्रे सर्वविघ्न प्रशमनाय सर्वराज्य वश्यकरणाय सर्वश्री पुरुषा कर्षणाय श्रीं ओम स्वाहा। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णौ तथाष्टमं नवमं भालचंद्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसंध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिं स्तोत्रं षड्भिर्मास फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति संकटनाशनं गणेशस्तोत्रम्। स्मरामि देवदेवेश वक्रतुंड महाबलं षडक्षरं कृपासिंधुं नमामि ऋणमुक्तये महागणपतिं देवं महासत्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरं एकदन्तं एक ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पे पूज्यमानं नमामि ऋणमुक्तये
पीतांबरं पीतवर्णं पीतगंधानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये नीलांबरं नीलवर्णं नीलगंधानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये धूम्रांबरं धूम्रवर्णं धूम्रगंधानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये सर्वांबरं सर्ववर्णं सर्वगंधानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये भद्रजातैंच रूपैंच पाशां कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये यः पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मास्याभ्यन्तरे चैव ऋणच्छेदो भविष्यति इति ऋणमोचन महागणपति स्तोत्रम्। शृणुध्व मृषयः सर्वे शनिपीडाहरं महाकवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनीश्वर्यप्रीतिकरं सर्वसौभाग्यदायकं ॐ श्री शनेश्वरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठैश्च मे कण्ठं भुजो पातु महाभुजः स्कन्धो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितः सथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतकवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतिवापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्ययजन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचे इत्येत् कवचं दिव्य सौर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः इति श्रीशनिकवचम्।